ॐ नमो भगवते वासुदेवाय। राजोवाच। येन येनावतारेण भगवान् हरिरीश्वरः करोति कर्णरम्याणि मनोज्ञानि जनः प्रभो। यच्छृण्वतोपैत्यरतिर्वितृष्णा सत्त्वं च शुध्यत्यचिरेण पुंसः। भक्तिर्हरौ तत्पुरुषे च सख्यं तदेव हारं वद मन्यसे चेत्। अथान्यदपि कृष्णस्य तोकाचरितमद्भुतम् मानुषं लोकमासाद्य तज्जातिमनुरुन्धतः। श्रीशुक उवाच। कदाचिदौत्थानिककौतुकाप्लवे जन्मर्क्षयोगे समवेतयोषिता वादित्रगीतद्विजमन्त्रवाचकैश्चकारसूनोरभिषेचनं सती। नन्दस्य पत्नी कृतमज्जनादिकं विप्रैः कृतस्वस्त्यजनं सुपूजितैः। अन्नाद्यवासस्रगभीष्टधेनुभिः सञ्जातनिद्राक्षमशीशयच्छनैः। औत्थानुकौत्सुक्यमना मनस्विनी समागतान् पूजयति व्रजौकसः। नैवाशृणोद्वैरुदितं सुतस्य सारुदन् स्तनार्थी चरणावुदक्षिपत्। अधश्चयानस्य शिशोरनोऽल्पकप्रवालमृद्वङ्घ्रिहतं व्यवर्तत। विध्वस्तनानारसकुप्यभाजनं व्यत्यस्तचक्राक्षविभिन्नकूबरम्। दृष्ट्वा यशोदा प्रमुखा व्रजस्त्रिय औत्थानिके कर्मणि याः समागताः। नन्दादयश्चाद्भुतदर्शनाकुलाः कथं स्वयं वै शकटं विपर्यगात्। ऊचुरव्यवसितमतीन् गोपान् गोपीश्च बालकाः। रुदतानेन पादेन क्षिप्तमेतन्न संशयः। न ते श्रद्दधिरे गोपा बालभाषितमित्युत। अप्रमेयं बलं तस्य बालकस्य न ते विदुः। रुदन्तं सुतमादाय यशोदाग्रहशङ्किता कृतस्वस्त्ययनं विप्रैः सूक्तैः स्तनमपाययत्। पूर्ववत् स्थापितं गोपैर्बलिभिः सपरिच्छदम्। विप्राहुत्वार्चयाञ्चक्रुर्दध्यक्षतकुशाम्बुभिः। ये सूयानृतदम्भेर्ष्या हिंसामानविवर्जिताः। न तेषां सत्यशीलानामाशिषो विफलाः कृताः। इति बालकमादाय सामर्ग्यजुरुपाकृतैः। जलैः पवित्रौषधिभिरभिषिच्य द्विजोत्तमैः। वाचयित्वा स्वस्त्ययनं नन्दगोपः समाहितः। हुत्वा चाग्निं द्विजातिभ्यः प्रादादन्नं महागुणम्। गावः सर्वगुणोपेता वासस्रग्रुक्ममालिनीः। आत्मजाभ्युदयार्थाय प्रादात्ते चान्वयुञ्जत। विप्रामन्त्रविदो युक्तास्तैर्याः प्रोक्तास्तथाशिषः। ता निष्फला भविष्यन्ति न कदाचिदपि स्फुटम्। एकदारोहमारूढं लालयन्ते सुतं सती। गरिमाणं शिशोर्वोढुं न सेहे गिरिकूटवत्। भूमौ निधाय तं गोपी विस्मिता भारपीडिता। महापुरुषमादध्यौ जगतामासकर्मसु। दैत्यो नाम्ना तृणावर्तः कंसभृत्यः प्रणोदितः। चक्रवातस्वरूपेण जहारासीनमर्भकम्। गोकुलं सर्वमावृण्वन्मुष्णंश्चक्षूंषिरेणुभिः। ईरयन् सुमहाघोरशब्देन प्रदिशो दिशः। मुहूर्तमभवद्गोष्ठं रजसा तमसावृतम्। सुतं यशोदानापश्यत्तस्मिन्यस्तवती यतः। नापश्यत् कश्चनात्मानं परञ्चापि विमोहितः। तृणावर्तनिसृष्टाभिः शर्कराभिरुपद्रुतः। इति खरपवनचक्रपां सुवर्षे सुतपदवीमबलाविलक्ष्य माता। अतिकरुणमनुस्मरन्त्यशोचद्भुवि पतितामृतवत्सका यथा गौः। रुदितमनुनिशम्य तत्र गोप्यो भृशमनुतप्तधियोऽश्रुपूर्णमुख्यः रुरुदुरनुपलभ्यनन्दसूनं पवन उपारतपां सुवर्षवेगे। तृणावर्तस्यान्तरयो वात्यारूपधरो हरन् कृष्णन्नभो गतो गन्तुं नाशक्नोद्भूरिभारभृत्। तमश्मानं मन्यमान आत्मनो गुरुमत्तया गले गृहीत उत्स्रष्टुं नाशक्नोदद्भुतार्भगम्। गलग्रहणनिश्चेष्टो दैत्यो निर्गतलोचनः अव्यक्तरावोऽन्यपतत्सह बालो व्यसुर्व्रजे। तमन्तरिक्षात्पतितं शिलायां विशीर्णसर्वावयवङ्करालं पुरं यथा रुद्रशरेण विद्धं स्त्रियो रुदत्यो ददृशुः समेताः। प्रादायमात्रे प्रतिहृत्य विस्मिताः कृष्णं च तस्योरसि लम्बमानं तं स्वस्तिमन्तं पुरुषादनीतं विहाय सा मृत्युमुखात् प्रमुक्तम्। गोप्यश्च गोपाः किल नन्दमुख्या लब्ध्वा पुनः प्रापुरतीव मोदम्। अहो बतात्यद्भुतमेष रक्षसा बालो निवृत्तिं गमितोऽभ्यगात् पुनः। हिंस्रस्वपापेन विहिंसितः खलः साधुः समत्वेन भयाद्विमुच्यते। किन्नस्तपश्चीर्णमधोक्षजार्चनं पूर्तेष्टदत्तमुत भूतसौहृदम्। यत्सम्परेतः पुनरेव बालको दिष्ट्या स्वबन्धून् प्रणयन्नुपस्थितः। दृष्ट्वाद्भुतानि बहुशो नन्दगोपो बृहद्वने वसुदेववचो भूयो मानयामास विस्मितः। एकदार्भकमादाय स्वाङ्कमारोप्य भामिनी प्रस्नुतं पाययामासस्तनं स्नेहपरिप्लुता। पीतप्रायस्य जननी सा तस्य रुचिरस्मितं मुखं लालयती राजञ्जृम्भतो ददृशे इदम्। खं रोदसी ज्योतिरनीकमाशाः सूर्येन्दुवह्निश्वसनाम्बुधींश्च द्वीपान्नगांस्तद्दुहित्रेर्वनानि भूतानि यानि स्थिरजङ्गमानि। सा वीक्ष्य विश्वं सहसा राजन् सञ्जातवेपथुः सम्मील्य मृगशावाक्षी नेत्रे आसीत् सुविस्मिता। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे तृणावर्तमोक्षो नाम सप्तमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्द गोविन्द।